नमस्कार। प्रातः स्मरणीय परम पूज्य गुरु जी के चरणों में मैं नमन अर्पित करता हूँ। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का स्वागत करता हूँ। यदि आप मेरे चैनल पे पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। शास्त्राणां लक्ष्यं कवीनां विशिष्टाः प्रयोगाः एव भवन्ति इति उक्तमासीत् पूर्वम्। अभिज्ञानशाकुन्तले एकं शृङ्गाररसस्य एकं लक्षणमुक्तं खलु मया। शृङ्गं हि मन्मथोद्भेदस्तदागमनहेतुकः उत्तमप्रकृतिप्रायः इत्यादि। अभिज्ञानशाकुन्तले दुष्यन्तः तथा वर्तते। बहुत्र वयं पश्यामः। दारत्यागी भवाम्याहो परस्त्रीस्पर्शपांसुलः इत्यादि स्वस्य उत्तमत्वं सः प्रदर्शयति। शकुन्तलायाम् अनुरक्तः इति हेतोः मन्मथोद्भेदस्तदागमनहेतुकः इत्येतदपि तत्र अन्वेति। एतादृश काव्यविषयाणां परीक्षा काव्यशास्त्रे भवति। अतः काव्यशास्त्रं काव्यस्य अङ्गं भवति। काव्यम् अङ्गी। तेन अङ्गिनः प्रयोजने उक्ते सति, ज्ञाते सति अङ्गस्यापि प्रयोजनं ज्ञातं भवति इति मत्वा अङ्गस्य काव्यशास्त्रस्य प्रयोजनम् अनुक्त्वा अङ्गिनः काव्यस्यैव प्रयोजनम् उच्यते। तर्हि काव्यस्य प्रयोजनानि कानि? विश्वनाथः किमिति प्रतिपादयति इति पश्यामः। चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते। तत्स्वरूपं निरूप्यते इत्यग्रे लक्षणं प्रतिगतम्। फलप्राप्तिः धर्मार्थकाममोक्षाः। शास्त्राध्ययनेन यत् प्राप्यते तदेव काव्यस्यापि फलम् इति विश्वनाथेन मन्यते। किन्तु चतुर्वर्गफलप्राप्तिः शास्त्रात् कथं भवति, काव्यात् कथं भवति इति ज्ञेयम् अस्माभिः। एष विचारः एव काव्यात् भेदकः भवति। किमर्थं काव्यं पठनीयम् इत्यस्य आधारः भवति। चतुर्वर्गफलप्राप्तिः अल्पधियामपि सुखात् भवति इति कारणमुक्तम्। अल्पधियामपि, अपि इति शब्देन किं गृह्यते? बुद्धिमन्तः तेपि गृह्यन्ते। बुद्धिमन्तैः शास्त्रादपि चतुर्वर्गफलप्राप्तिः प्राप्यते एव, चतुर्वर्गाः प्राप्यन्ते एव। मंदमतयः किंचित् बुद्धिः तीक्ष्णा नास्ति, किंचित् मंदा वर्तते, शास्त्राध्ययनं कर्तुं ते न शक्नुवन्ति, कृते चतुर्वर्गफलप्राप्तिः कथं भवति? काव्यात् भवति इत्येव विश्वनाथेन स्पष्टम् उच्यते। काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते इत्युक्तं। काव्यादेव, काव्यं विना अन्यस्मात् कस्मादपि चतुर्वर्गफलप्राप्तिः अल्पधियामपि सुखात् न लभ्यते इति अस्य तात्पर्यं भवति। अत्र काव्यादेव इत्यत्र एवकारः प्रयुक्तः। एवकारस्य कति अर्थाः सन्ति? कतिधा प्रयुज्यते एवकारः? त्रिधा प्रयुज्यते। एवकारस्त्रिधा मतः इति उक्तमस्ति। कुत्र कुत्र प्रयुज्यते?
कुत्रचित् विशेष्येण सह प्रयुज्यते, कुत्रचित् विशेषणेन सह, अन्यत्र कुत्रचित् क्रियया सह। सर्वत्रापि अन्यः एव अर्थः भवति। तर्हि विशेष कः अर्थः? अन्ययोगव्यवच्छेदः शूरः इति अस्ति प्रयोगः। विशेष्यपदं शूरः इति विशेषणपदम् इति जानीमः। कुत्र प्रयुक्तः? रामपदेन सह प्रयुक्तः। राम अनेन किं अस्मिन् शूरत्व व्यवच्छेदः अन्यः अन्यः, तत्र शूरत्वस्य योगः नाम अन्ययोगः, तस्य व्यवच्छेदः सञ्जातः। तेन विशेष्यगत एवकारस्य अन्ययोगव्यवच्छेदः अर्थः भवति। विशेषणगत एवकारस्य अयोगव्यवच्छेदः अर्थः। शङ्खः पाण्डुर एव इति तस्य उदाहरणं भवति। इत्यस्य कः अर्थः? कदापि शङ्खे पाण्डुरवर्णस्य अयोगः न सम्भवति, सदापि पाण्डुरवर्णः शङ्खे भवत्येव। अतः अयोगस्य व्यवच्छेदः। शङ्खे कदापि पाण्डुरवर्णस्य अयोगः न भवति, अयोगस्य व्यवच्छेदः। क्रियागत एवकारस्य अत्यन्तायोगव्यवच्छेदः अर्थः भवति। नीलं सरोजं भवत्येव इति अस्ति प्रयोगः। अत्यन्तायोगः इत्युक्ते त्रिषु कालेषु अपि, पूर्वमपि नासीत्, भूतकाले इदानीमपि नास्ति योगः इत्युच्यते। अत्यन्तायोगस्य व्यवच्छेदः नीलं त्रैकालिक अभावः नास्ति, तस्य भवत्येव, पूर्वं वा आसीत् इदानीं वा अस्ति, कदाचित् भवत्येव इति। तेन अत्यन्तायोगव्यवच्छेदः क्रियागतस्य अर्थः भवति। तर्हि अत्र तत्स्वरूपं निरूप्यते इति अस्ति। काव्यादेव इत्यत्र काव्यं किं, विशेष्यं वा विशेषणं वा क्रिया वा इति ज्ञातव्यम् अस्माभिः। तेन विशेष्यगत एवकारस्य अन्ययोगव्यवच्छेदः अर्थः इति ज्ञातम् अस्माभिः। अतः अत्र कः अर्थः पर्यवसितः? काव्यादेव भवति, काव्यात् अन्यं यदस्ति, कस्मादपि अल्पधियामपि सुखात् चतुर्वर्गफलप्राप्तिः न भवति इत्येतत् सिद्ध्यति। एवं शास्त्रात् यत् प्रयोजनं प्राप्यते तदेव प्राप्यते काव्यादपि, किन्तु शास्त्रात् प्राप्यते कष्टेन, अत्र तु सुखात् लभ्यते इति काव्यस्य। अग्रे पश्यन्तु। चतुर्वर्गफलप्राप्तिः काव्यतः किं ज्ञानं ददाति? कर्णादिवत् इत्यादि कृत्याकृत्य प्रवृत्ति निवृत्ति उपदेशद्वारेण सुप्रतीता एव भवति। रामादिवद् वर्तितव्यम्। रामः विग्रहवान् धर्मः इत्युक्तं वाल्मीकिमहर्षिभिः। तेन रामः यस्मिन् मार्गे गतवान् तस्मिन्नेव मार्गे सर्वैः अपि गन्तव्यम्। रावणः यस्मिन् मार्गे गतवान् तस्मिन् मार्गे न गन्तव्यम्। रामेण यत् कृतं तदस्माभिः करणीयम्, रावणेन यत् कृतं तन्न करणीयम्। अतः कृत्य अकृत्य पुनः प्रवृत्ति निवृत्ति
रावणस्य प्रवृत्तिरासीत् तस्मिन् कार्ये अस्माकमपि प्रवृत्तिर्भवेत्। यस्मिन् कार्ये परस्त्री अपहरणादिषु कार्येषु रावणस्य प्रवृत्तिः आसीत् तादृशे निन्द्यकार्ये अस्माकं प्रवृत्तिः न स्यात् इति पर्यवसितम्। सुप्रतीता एव इति वदति, नाम सुस्पष्टमेव। काव्यं यदि अस्माभिः पठ्यते तर्हि एतत्तु स्पष्टतया ज्ञायते अस्माभिः। यतोहि शास्त्रमपि एतमेव खलु। शास्त्रस्य किं लक्षणं? प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तत् शास्त्रमिति कथ्यते इति शास्त्रलक्षणमस्ति। काव्यमपि तदेव यदि उपदिशति, प्रवृत्तिनिवृत्तिः पुनः कृत्याकृत्यम् एवं तर्हि तदपि, परन्तु शास्त्रस्य रीतिः भिन्ना, काव्यस्य रीतिः भिन्ना। अत्र विश्वनाथः स्वकीय काव्यप्रयोजनम् उपन्यस्य भामहस्यापि काव्यप्रयोजनम् उपन्यस्य भामहेन उक्तमपि काव्यप्रयोजनम् एवम् उपन्यस्यति। धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवणम्। धर्मार्थकाममोक्षेषु एषः अपि तदेव वदति। चतुर्वर्गफलप्राप्तिः इति विश्वनाथेन यदुक्तं तदेव अत्र चतुर्वर्गफलप्राप्तिः इति स्वस्य उपस्कारकत्वेनैव भाष्य मतं तेन प्रस्तुतम्। धर्मार्थकाममोक्षेषु कलासु नाम चतुष्षष्टिकलाः याः भवन्ति, प्रतिपादनं तेषां भवति। अतः सह कलासु वैचक्षण्यमपि जायते भामहस्य अभिप्राये। पुनः काव्यस्य पठनेन तत्रस्थ पात्राणां प्रभावात्, उत्तम विचाराणां प्रभावात् कीर्तिः प्रीतिः प्राप्यन्ते। अत्र कीर्तिः इति यदस्ति तत्तु कवेः, सहृदयस्य। पुनः धर्मार्थकाममोक्ष प्राप्तिः कलासु वैचक्षण्यं मनसि हृदयानां भवति। अग्रे वृत्तौ काव्यात् धर्मार्थकाममोक्षाः कथं लभ्यन्ते इति विश्वनाथः विवृणोति। काव्यात् धर्मप्राप्तिः भगवान् नारायणचरणारविन्दस्तवादिना, नारायणादिदेवतानां चरणारविन्दस्तवादिना धर्मप्राप्तिः भवति। एकः शब्दः सुप्रयुक्तः सम्यक् ज्ञातः स्वर्गे लोके कामधुक् भवति इति उक्तं खलु। एतत् अपि विश्वनाथेन उक्तमस्ति। एकः शब्दः उक्तः नाम साधुरूपेण, कुत्रापि दोषः यत्र नास्ति यस्मिन् शब्दे। अपभ्रंशाः अपि भवन्ति शब्दानां। साधुशब्दः एकः भवति, असाधुशब्दाः बहवः भवन्ति इति महाभाष्यकारेण उक्तमस्ति। गौः इति साधुशब्दः भवति, गावी गोणी गोपोतलिका इत्यादि शब्दाः असाधुशब्दाः भवन्ति इति तैः उक्तं वर्तते। तेन प्रयुक्तः स्वर्गे लोके भवति, स्वर्गेऽपि लोकेऽपि। कामधुक् नाम कामं दोग्धि यदिष्यते तत् प्राप्यते। शुद्ध शब्दानां तेन तादृश भगवन्नारायण चरणारविन्दस्तवादिना धर्मः प्राप्यते यदि तत्तु सुष्ठु प्रयुज्यते। पश्यामः तस्य फलप्राप्तौ फलाशंसा भवति खलु। किं फलं प्राप्यते अस्य पारायणेन इत्यादि तत्र उक्तमस्ति। धर्मार्थी प्राप्नुयात् धर्मम् इत्युक्तमस्ति।
धर्मं यः इच्छति तस्य कृते धर्मः अपि प्राप्यते विष्णुसहस्रनामादि पारायणेन पठनेन। एवं धर्मप्राप्तिः भवति। अर्थप्राप्तिस्त्यक्षसिद्धः। राजाश्रयं प्राप्य अर्थसम्पादनं कुर्वन्ति स्म। एकत्र वदति तस्य आस्थाने सः आस्थानकविः आसीत्। विद्वान् दीनारलक्षेण प्रत्यहं कृतवेतनः इति। प्रतिदिनं 1,00,000 धनं गौरवधनरूपेण तस्मै दीयते स्म। एवम् अर्थप्राप्तिरपि काव्यात् सिद्धा एव। पुनः कामप्राप्तिः अर्थद्वारा। अर्थः यदि प्राप्यते तर्हि अस्माकं कामानाम् इच्छानां पूरणं कर्तुं शक्यते। तर्हि मोक्षः कथं प्राप्यते इति किञ्चित् विचारार्हः विचारः वर्तते। मोक्षप्राप्तिश्च एतज्जन्य धर्मफल अननुसन्धानात् इति स्पष्टीकृतं विश्वनाथेन। कथमेतत्? इदानीं नारायणचरणारविन्दस्तवादिना इति उक्तं खलु। इदानीं पारायणादिकम् अस्माभिः क्रियते, तेन धर्मः प्राप्यते। तादृश धर्मेण अर्थः अपि प्राप्यते, अर्थेन कामानां पूर्तिरपि भवति। परन्तु एतज्जन्य नाम नारायणचरणारविन्दस्तवादिना जन्येन धर्मेण यत् फलं प्राप्यते तादृशे फले अस्माभिः अनुसन्धानं न करणीयम्। एतज्जन्य धर्मफल अननुसन्धानात् इति एतत् यदुक्तं भगवद्गीतायां कर्मण्येवाधिकारस्ते मा फलेषु कदाचन इति। निष्कामकर्मणि एव अस्य पर्यवसानं भवति। यदि फलमुद्दिश्य वयं किमपि कुर्मः तर्हि पुनः मोक्षः न प्राप्यते। अतः एतत् फल अननुसन्धानं नाम निष्कामकर्म एव पर्यवसानं भवति। पुनः मोक्षोपयोगी वाक्ये व्युत्पत्त्याधारः च इति उक्तं। काव्येषु वाक्यानि इति अन्वे नाम कदाचित् काव्यपठनावसरे तादृशवाक्यम्। उदाहरणार्थं रघुवंशमहाकाव्ये अजस्य पत्नी इंदु अजस्य विलापः अत्यन्तं दुःखजनकः आसीत्। ये पश्यन्ति तं तेषां मनस्सु अपि अत्यन्तं दुःखं जनयति स्म। तस्य दुःखं कथमपि न शान्तं बन्धुजनानां समाधानेनापि। तदनन्तरं वसिष्ठमहर्षि वदन्ति यत् मरणं प्रकृतिः शरीरिणां विकृतिर्जीवितमुच्यते बुधैः। एतद् वाक्यं केवलम् अजस्य समाधानं, तथापि अस्य विचारः यदि अस्माभिः क्रियते तर्हि जीवनम् अनित्यम्। एकस्मिन् दिने मरणम् अवश्यम् आगच्छति, प्राप्यते, निवारयितुं न शक्यते। अतः अस्माभिः भगवन्मुखैः भाव्यम् इति ज्ञानम् अवश्यं भवति। पुनः शृङ्गारप्रधानकाव्यं भवति अभिज्ञानशाकुन्तलं। तत्रापि अन्ते भरतवाक्ये सर्वेषां कृते शुभाशंसनं कृत्वा दुष्यन्तः एवं वदति, ममापि च क्षपयतु नीललोहितः पुनर्भवं पुनः मम जन्म मास्तु, पुनर्जन्म मास्तु, मोक्षः मम भवेत् इत्येव। तर्हि सर्वेषामपि शास्त्राणां यथा मोक्षप्राप्तिरेव उद्दिष्टा वर्तते तथैव काव्यानामपि इति वक्तुं शक्यते। तेन अवश्यम् इति वक्तुं शक्यम्। शास्त्रादपि चतुर्वर्गफलं काव्यादपि भवति इति चेत् द्वयोः भेदः
प्रतिपादयति विश्वनाथकविराजः चतुर्वर्गफलप्राप्तिः वेदशास्त्रेभ्यः नीरसदेव परिणतबुद्धीनामेव जायते। वेदशास्त्र पठितुम् अथवा यथा इच्छा न भवेत् नीरसतया प्रतिपाद्यते। नीरसता यत्र जायते सुखं तु न जायते, दुःखमेव जायते। भवति परन्तु नीरसता भवति ज्ञातुम् अत्यन्तं कठिनं। वेदवाक्यानि शास्त्रवाक्यानि सुलभतया न ज्ञायन्ते। पुनः केषां तत्र अधिकारिणः अपि केचन एव भवन्ति, सर्वे न भवन्ति। परिणतबुद्धीनामेव जायते। ये परिणतबुद्धयः नाम अत्यन्तं बुद्धिमन्तः तीक्ष्णमतयः इत्यर्थः, तेषामेव जायते। तर्हि काव्यात् किं भवति, कथं भवति? परमानन्दसन्दोहजनकतया सुखादेव सुकुमार काव्यादेव इति उक्तं। परमानन्दसन्दोहजनकतया परमानन्दसमूहः, न केवलं स्वल्पः आनन्दः किन्तु परमानन्दस्य पङ्क्तिरेव भवति काव्यस्य पठनेन। तेन परमानन्दसन्दोहजनकतया काव्यं जनयति। किं जनयति? परमानन्दसन्दोहं। सुखादेव चतुर्वर्गफलप्राप्तिः भवति काव्यात्। दुःखं किमपि नास्ति। किमर्थमिति चेत् परमानन्दसन्दोहः जायते तेन इति उक्तं खलु। तर्हि अधिकारिणः के काव्यस्य? नाम काव्यात् लभ्यस्य चतुर्वर्गस्य सर्वेपि भवन्ति। सर्वे इत्युक्ते सुकुमारबुद्धीनामपि काव्यात् पूर्वं किमुक्तं? बुद्धीनाम् एव इति उक्तः। तत्र सुकुमारबुद्धीनां प्रवेशः नास्ति, केवलं परिणतबुद्धि भवति वेदकाव्येभ्यः। परन्तु अत्र अपि इति शब्दः प्रयुक्तः। के गृह्यन्ते? बुद्धीनामपि चतुर्वर्गफलप्राप्तिः भवति, परिणतबुद्धीनामपि भवति। अपि शब्देन परिणतबुद्धयः अपि गृह्यन्ते। सुकुमारमतीनां चतुर्वर्गफलप्राप्तिः भवति इत्युक्ते परिणतबुद्धीनां न भवति इति न, तेषामपि भवति। यतोहि ते अत्यन्तं तीक्ष्णमतयः भवन्ति। शास्त्रमेव ज्ञातुं ये शक्नुवन्ति ते काव्यं ज्ञातुं न कश्चन प्रश्नः भवति। परन्तु शास्त्रं ये ज्ञातुं शक्नुवन्ति ते सर्वेपि काव्यमपि ज्ञातुं शक्नुवन्ति इति न। वस्तुतः वास्तवः विचारः सः न भवति। तत्तु अग्रे वयं चर्चां कुर्मः तद्विषये। एवं शास्त्रकाव्ययोः भेदः विश्वनाथेन सुस्पष्टतया प्रतिपादितः। कुन्तकाचार्यः अपि वदति, कटुकौषधवत् शास्त्रम् अविद्याव्याधिनाशनम् आह्लाद्यमृतवत् काव्यम् अविवेकगदापहम् इति। शास्त्रं अविद्यारूपव्याधिं नाशयति, परन्तु कटुकौषधवत् भवति। औषधं कटु एव भवति सामान्यतः, रोगशमनमपि करोति। परन्तु औषधस्य सेवने रोगी महत् दुःखम् अनुभवति। यतः तत् कटु भवति, रसनायै न रोचते, तथापि अनिवार्यतया तत्तु सेवनीयं भवति। शास्त्रमपि तथैव। किन्तु काव्यं कीदृशम्? आह्लाद्यमृतवत् काव्यम् अविवेकगदापहम्। आह्लादि अमृतवत्, यत् अमृतम् आह्लादं ददाति, सन्तोषं ददाति, तद्वत् भवति काव्यम्। नाम प्रयोजनद्वयं काव्यस्य पठनेन। यथा सेवनेनापि आनन्दः, अमृतस्य सेवनमपि आनन्दं ददाति, पुनः अमरत्वं ददाति इति फलमपि ददाति। एवं शास्त्रे यद्यपि
अविद्याव्याधिः नाश्यते, तथापि पठनावसरे दुःखमनुभूयते। अपि अविवेकः नाश्यते, किन्तु पठनावसरे परमानन्दः जायते। इत्येष एव तयोः भेदः भवति। एतस्य किञ्चित् काव्येषु कानिचन उदाहरणानि पश्यामः। भवन्तः सर्वे जानन्ति एव। स्तोत्रकाव्यानि विरचितानि, यतोहि ते महाकवयः भवन्ति। वेदान्तित्व महाकवित्वयोः अभूतपूर्वं परमरमणीयं च सामानाधिकरण्यमस्ति तेषु। वेदान्तिनः अपि भवन्ति, महाकवयः अपि। तेषां सिद्धान्तः कः? अहं ब्रह्मास्मि, सर्वं खल्विदं ब्रह्म इत्यादि। एतानि महावाक्यानि इत्युच्यन्ते वेदान्ते। किन्तु अनेन वाक्येन अस्माभिः तद् ब्रह्म अनुभूयते वा न इत्येव उत्तरं सर्वेषामपि, मम भवतामपि। किन्तु एष एव विचारः। काव्यमयवचसापि प्रतिपादितं, येन सर्वेपि तत् ज्ञातुं शक्नुयुः। तस्य तात्पर्यं मोहमुद्गरे एवमुक्तं, त्वयि मयि चान्यत्रैको विष्णुः, व्यर्थं कुप्यसि मयि असहिष्णुः, सर्वस्मिन्नपि पश्यात्मानं, सर्वत्रोत्सृज भेदज्ञानम्। सर्वम् एकमेव वर्तते, सर्वत्रापि ब्रह्म एकमेव अस्ति इत्यादि विचारः। एवं काव्यमयवचसा विष्णुः वर्तते, वेवेष्टि व्याप्नोति इति विष्णुः सर्वत्रापि अस्ति परमात्मा, सः एव मयि अपि अस्ति, अन्यत्र सर्वत्रापि सः एव अस्ति। तर्हि अहं भिन्नः, त्वं भिन्नः इत्यादि भेदज्ञानं किम्? तत्तु वाक्येन महावाक्यैः वा प्रतिपाद्यते चेत् सर्वथा अवगन्तुं न शक्यते सामान्यजनैः। परन्तु एवं काव्यमयवचसा यदि उच्यते तर्हि झटिति सामान्यः जनः अपि उक्तं खलु सुकुमारबुद्धिः इति, तैः अपि झटिति ग्रहीतुं शक्यते। अलङ्कारप्रयोगपूर्व तत्त्वानि प्रतिपादितानि। आत्मानं रथिनं विद्धि, शरीरं रथमेव तु, बुद्धिं तु सारथिं विद्धि, मनः प्रग्रहमेव च इत्यादिषु तत् दृश्यते अस्माभिः। वेदे सत्यं वद, धर्मं चर इत्युच्यते, उपदिश्यते। किन्तु सत्यं नाम किं, धर्मः कः इति ज्ञातुं महानेव परिश्रमः अस्माभिः करणीयः भवति। जैमिनिसूत्रे उक्तमस्ति, चोदनालक्षणः अर्थः धर्मः इति। झटिति ज्ञायते अर्थः, तात्पर्यं। गुरूपदेश ज्ञायते चेदपि महता परिश्रमेणैव, न तु सुलभतया। किन्तु आदिकाव्ये रामायणे पठिते सति रामभरतादीनां पात्रं दृष्ट्वा तैः यथा अहमहमिकया सत्यपालने धर्माचरणे च प्रवर्त्यते इति प्रत्यक्षतया अस्माभिः द्रष्टुं शक्यते। शूराग्रणीः रामः तानपि पराजित्य राज्यं स्वायत्तीकर्तुं शक्नोति स्म, वनं गच्छतु इति यदा आदिष्टः सः, किन्तु तेन तथा न कृतम्। पितृदेवो भव इत्युक्तं खलु वेदे, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव इत्यादि। पितृदेवो भव इति वेदवाक्यं सार्थकयन् ससन्तोषमेव सः वनं जगाम। भरतः स्वहस्त एव वर्तमानं राज्यम् इदम् अग्रजस्य न तु मम, सिंहासने न
सर्वाण्यपि राजभोग्यानि हस्तगतानि आसन् तस्य यः कोऽपि स्म तथापि भरतेन तत् त्यक्तम्। इदं रामस्य इत्येव तस्य मनसि भावना आसीत्। कः श्रेष्ठः, रामो वा भरतो वा? प्रायः तुलायाः पार्श्वे एकत्र रामः उपावेश्यते, एकत्र भरतः उपावेश्यते इति चिन्तयतु। अवश्यमेव निश्चितरूपेण तुलायाः तुलाद्वयमपि समरेखायामेव तिष्ठति, उच्चावचं सर्वथा न भवति। एतादृशधर्मस्य ज्ञानं शास्त्रेभ्यः एतावत् सुलभतया आनन्दपूर्वकं लभ्यते वा? सत्यं नाम किं तर्हि? इदानीं धर्मः ज्ञातः अस्माभिः। महाभारते उक्तं किमित्युक्तं? यथा श्रुतं यथा दृष्टम् आत्मना यद्यथा कृतं, यद् दृष्टमस्माभिः, यत् श्रुतमस्ति, यत् कृतमस्ति अस्माभिः, तस्य तस्य अविकारेण वचनं सत्यमुच्यते। यदस्ति तदेव वक्तव्यं, तदेव सत्यम्। अन्यथा कृत्वा न वक्तव्यम्, अथवा अस्मदीयं किमपि तत्र संयोज्य न वक्तव्यं। यथा दृष्टं यथा श्रुतं यद्यद् कृतम् अविकारेण तस्य वचनमेव सत्यमित्युच्यते। इदानीं भवन्तः एव चिन्तयन्तु, एतत् सर्वं दृष्टं खलु अस्माभिः। तर्हि चतुर्वर्गफलप्राप्तिः शास्त्रादपि भवति काव्यादपि भवति। तर्हि शास्त्रपठनं समीचीनं वा? समीचीनम् इति न। शास्त्रपठने तु कष्टम् अनुभूयते, दुःखम् अनुभूयते, परन्तु करणीयं। शास्त्रपठनं न करणीयमिति सर्वथा नोच्यते, न वक्तव्यमपि। काव्यात् तु एवं सुलभतया जीवनस्य लक्ष्यं साधितं भवति। अग्रे किं वक्ष्यति विश्वनाथकविराजः? परिणतबुद्धिभिः सत्सु वेदशास्त्रेषु किमिति काव्ये यत्नः करणीयः इति कश्चन प्रश्नः अत्र उदेति। भवतु नाम सुकुमारमतीनां तु तेषां सामर्थ्यमेव तथा भवति। ते शास्त्रज्ञानं प्राप्तुं नेच्छन्ति, न शक्नुवन्ति। शास्त्राणाम् अर्थम् अवगन्तुमपि ते असमर्थाः भवन्ति। भवतु नाम सुकुमारबुद्धीनां काव्याध्ययनमेव भवतु। परन्तु परिणतबुद्धिभिः किमर्थं काव्यं पठनीयं? ते शास्त्रं पठितुं समर्थाः खलु। शास्त्रमेव पठन्तु। यतोहि मन्दमतयः सुकुमारमतयः अनिवार्यतया काव्यं पठन्ति। यदि परिणतबुद्धयः अपि काव्यमेव पठन्ति, शास्त्रं न पठन्ति, तर्हि शास्त्राणां प्रयोजनमेव नश्यति, शास्त्राणाम् आवश्यकता एव न भवति इति वक्तव्यं भवति। तथा न भवेत्। अतः परिणतबुद्धिभिः सत्सु वेदशास्त्रेषु किमिति काव्ये यत्नः करणीयः इति प्रश्नः यदि क्रियते, तर्हि तस्य उत्तरमपि विश्वनाथेन दीयते। कटुकौषधोपशमनीयस्य रोगस्य सितशर्करोपशमनीयत्वे कस्य वा रोगिणः सितशर्करा प्रवृत्तिः साधीयसी न स्यात् इति। इदानीम् औषधेषु कानिचन औषधानि अत्यन्तं कटु भवन्ति, रोगिणः कृते अत्यन्तं दुःखं जनयन्ति, परन्तु रोगशमनं भवति। स एव रोगः स्थितशर्करया अपि शान्तः भवति। तर्हि इदानीं कुत्र प्रवृत्तिः? कटुकौषधसेवने वा स्थितशर्करा सेवने वा? अस्य प्रश्नस्य आवश्यकता एव नास्ति। सुलभतया यत् प्राप्तुं शक्यते तत् उत्सहते। अतः स्थितशर्करायामेव प्रवृत्तिः साधीयसी स्यात्। अस्य कुत्र तात्पर्यं? किं वक्तुमिच्छति विश्वनाथ? परिणतबुद्धयः शास्त्राध्ययनं कर्तुं शक्नुवन्ति इति तु सत्यं, किन्तु तैः अपि काव्यात् सुलभतया चतुर्वर्गप्राप्तिः भवति चेत् तैः अपि काव्यादेव तत् प्राप्तुं शक्यते। किमर्थं शास्त्राध्ययनस्य कष्टम् अनुभूयते इति अस्य तात्पर्यं भवति। अतः वेदशास्त्रेषु सत्स्वपि
काव्यम् उपादेयं स्वीकरणीयम्। काव्यस्य उपादेयता अग्निपुराणे एवमुक्ता। नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा इति। नरत्वं दुर्लभं लोके, नरजन्म अत्यन्तं दुर्लभं, तत्रापि विद्या विद्यावत्वं विद्वत्वम् इतोपि दुर्लभम्। विद्वत्वमपि कदाचित् स्यात्, किन्तु कवित्वम् इतोपि अधिकतया दुर्लभम्। विद्वत्वम् अस्ति चेत् कवित्वं भवति इति न। कवयः विद्वांसः एव भवन्ति, परन्तु विद्वांसः सर्वेपि कवयः भवन्ति इति न। पुनः तत्रापि कवित्वमस्ति चेदपि शक्तिः नाम प्रतिभा, यत् पूर्वजन्मनः संस्कारविशेषः भवति, तदत्यन्तं दुर्लभम् इत्युक्तमस्ति। तेन यः नरः भवति, यः विद्वान् भवति, तत्रापि कविः भवति, तत्रापि प्रतिभाकविः भवति, कालिदासवत्। तादृशकविभिः विरचितं काव्यं सर्वथा उपादेयं, निराकर्तुं न योग्यं। मया पूर्वमेव यदुक्तं मरणं प्रकृतिशरीरिणाम् इत्यादि वाक्यानि, तादृशवाक्यैः कवयः लोकाय मार्गदर्शनं कुर्वन्ति। सुलभतया तत्त्वं यथा ज्ञातुं शक्नुयुः सर्वे, तथा कुर्वन्ति ते। अतः काव्यम् अवश्यम् उपादेयम्। तथैव उक्तमस्ति त्रिवर्गसाधनं नाट्यम् इति। नाट्यं यतोहि काव्ये श्रव्यकाव्यं दृश्यकाव्यम् इति द्विधा विभागः कृतः। एतत् नाट्यं नाम नाटकं, रूपकाणि इति यदुच्यते अस्माभिः, 10 रूपकाणि 18 उपरूपकाणि सर्वाणि अपि दृश्यकाव्यानि। तानि अपि त्रिवर्गं साधयन्ति। त्रिवर्गं नाम धर्म अर्थ काम एते। मोक्षः तत्र नान्तर्भवति। तथैव विष्णुपुराणेपि उक्तं प्रस्तुतमस्ति। काव्यालाप गीतकान्यखिल आलापाः नाम काव्ये वाक्यानि, वाचः वचनानि दृश्यरूपाणि, केचन अखिलानि सर्वाणि अपि। नाट्यं वा भवतु श्रव्यकाव्यं वा भवतु, शब्दमूर्तिधरस्य विष्णोः अंशाः एते भवन्ति। मूर्तिः नाम देहः। स्त्रियां मूर्तिस्तनुस्तनुः इति अस्ति कोशे। तेन मूर्तिः नाम देहः। शब्दरूपदेहं यः धारयति विष्णुः, तस्यैव अंशाः एते भवन्ति, काव्यानि नाटकानि च। अतः सर्वथा उपादेयानि इति अत्र प्रतिपादितमस्ति। एवं रीत्या काव्यानाम् उपादेयता विश्वनाथेन प्रतिपादिता। एवम् उपादेयता यदि अस्ति काव्यस्य, तर्हि तस्य स्वरूपमपि वक्तव्यं खलु। अतः अग्रे तस्य काव्यस्य स्वरूपं वक्ति। इदानीम् एतावता विश्वनाथेन किं किं प्रतिपादितं, चतुष्टयं प्रतिपादितम्। एतत्तु सर्वेषामपि आदौ ग्रन्थकारैः निबध्यते अनुबन्धचतुष्टयम्। अनुबन्धः नाम शिष्यप्रवृत्तिप्रयोजकज्ञानविषयः। एतत् नास्ति चेत् काव्येषु वा ग्रन्थेषु वा प्रवृत्तिः न जायते। अधिकारी, विषयः, सम्बन्धः, प्रयोजनम्, एतानि 4 अनुबन्धाः इत्युच्यन्ते। तेन अनुबन्धचतुष्टयम् इत्युच्यते। ग्रन्थादौ किमर्थं वक्तव्याः एते? एतदर्थम् एवमुक्तं, विना विषयसम्बन्धौ
अव्याख्येयो भवेत् ग्रन्थः। यदि यथा अव्याख्येयः भवति पठितुं योग्यः न भवति। अतः एतेषां पठनार्थम् अनुबन्धचतुष्टयम् अवश्यं वक्तव्यं भवति। एकैकशः अस्य स्वरूपं पश्यामः। शास्त्रस्य अथवा काव्यस्य पठने सर्वेपि अधिकारिणः जानन्ति भवन्तः। रसः काव्यस्य आत्मा भवति। रसास्वादः एव काव्यस्य परमं प्रयोजनभिः उक्तम्। तर्हि पठने अधिकारी कः भवति? काव्यास्वादनतत्परः एव भवति। तदर्थमेव सर्वेपि विषयाः तत्र उच्यन्ते। सहृदय स एव एतावत् पर्यन्तं यदुक्तं काव्यान्तर्भूताः रसगुण अलङ्कारादयः सर्वेपि तस्य विषयाः भवन्ति। सः अपि तत्र वक्तव्यः तत्र भवन्ति इति अस्ति अस्मिन् ग्रन्थे इत्येव न ज्ञायते। अग्रे सम्बन्धः कयोर्मध्ये? ग्रन्थे प्रतिपादितविषययोर्मध्ये। ग्रन्थः कः? तत्र प्रतिपादितः विषयः कः? तत्र सम्बन्धः भवेत्। ग्रन्थस्य नाम एव अन्यदस्ति, विषयाः एव अन्ये सन्ति चेत् असम्बन्धः भवति। अतः सम्बन्धः कः भवेत्? ग्रन्थे प्रतिपादितस्य विषयस्य च प्रतिपाद्य प्रतिपादकभावसम्बन्धः भवति। प्रतिपाद्याः विषयाः, प्रतिपादकः ग्रन्थः। रसगुणादयः प्रतिपाद्यन्ते इति ते प्रतिपाद्याः भवन्ति। तत् प्रतिपादयति इति प्रतिपादकः ग्रन्थः। सम्बन्धस्य घटनं कथं वक्तव्यमत्र? विषयबाध्यता निरूपित प्रतिपादकः ग्रन्थे भवति। ग्रन्थनिष्ठ प्रतिपादकता निरूपित प्रतिपादक विषयेषु भवति। एवं प्रतिपादकः भवति विषयस्य ग्रन्थे प्रतिपादितस्य विषयस्य च। तथैव प्रयोजनमपि वक्तव्यं। पर्यन्तं यदुक्तम् अस्माभिः, एते चत्वारः अनुबन्धाः एते अवश्यमेव ग्रन्थे आदौ भवेत्। किमर्थं? प्रवृत्त्यर्थम्। ये पठितुमिच्छन्ति तान् विषयान् तेषां प्रवृत्त्यर्थम्। एवम् अद्य अस्माभिः काव्यप्रयोजनं प्रधानतया दृष्टम्। काव्यप्रयोजनेषु अपि बहवः अंशाः अस्माभिः अद्य ज्ञाताः। तेपि विषयाः अवश्यं ज्ञेयाः शास्त्र अध्येतृभिः इति मत्वा तत्तु विवरणसहितमेव मया अत्र प्रस्तुतम्। ह्यः पुनः अद्य ये विषयाः प्रतिपादिताः कृपया नूतनतया ये काव्यशास्त्रे प्रविष्टाः सन्ति छात्राः, तैः अवश्यम् एते विषयाः पुनः नो चेत् शास्त्रविषयाः एवं यत् कदाचित् अवसरे सर्वं ज्ञातमिति भाति, तदनन्तरं न भवेत्। तु मन्तव्यं